श्रीकृष्णस्तुतिः। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशाः नटो नाट्यधरो यथा तथा परमहंसानाम् मुनीनाम् अमलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येमहि स्त्रियः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यथा ऋषिकेशखलेन देवकी कंसेन रुद्धातिचिरं शुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात्। विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः। विपदः सन्तु नः शाश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनम्। जन्मैश्वर्यश्रुतश्रीभिः एधमानमतः पुमान् नैवार्हत्यभिदातुम् वै त्वाम् अकिञ्चन गोचरम्। नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः। मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समञ्चरन्तम् सर्वत्र भूतानाम् यन्मितः कलिः। न वेद कश्चित् भगवंश्चिकीर्षितम् तवेह मानस्य नृणाम् विडम्बनम् न यस्य कश्चिद्दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम्। जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ्ऋषिषु यादस्सु तदत्यन्तविडम्बनम्। गोप्याददे त्वयि कृतागसिदाम तावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भीरपि यद्विभेति। केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यतोः प्रियस्यान्ववाये मलयस्येव चन्दनम्। अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम्। भारावतारणायान्ये भुवो नाव इवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः। भवेऽस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन। शृण्वन्ति गायन्ति गृणन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः। त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमम् पदाम्बुजम्। अप्यद्यनस्त्वम् स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः। येषाम् न चान्यद्भवतः पदाम्बुजात् परायणम् राजसुयोचिताम् हसाम्। के वयम् नाम रूपाभ्याम् यदुभिः सह पाण्डवाः भवतो दर्शनम् यर्हि ऋषिकाणामिवेशितुः। नेयम् शोभिष्यते तत्र यथेदानीम् गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः। इमे जनपदाः स्वृद्धाः सुपक्वौषधिवीरुधः वनाद्रिनद्युदन्वन्तो ह्येधन्ते तव वीक्षितैः। अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमम् छिन्धि दृढम् पाण्डुषु वृष्णिषु। त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गे वोघमुदन्वती। श्रीकृष्ण कृष्ण सखवृष्ण्यषभावनिधृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते। श्रीकृष्ण कृष्ण सखवृष्ण्यषभावनिधृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते। नमो विज्ज्वलनेत्रसिंह नमो नमो ब्रह्मितभूतसिंह नमो नमो निर्मलचित्तसिंह नमो नमो निर्जितकालसिंह नमो नमः कल्पितकल्पसिंह नमो नमः कामदकामसिंह नमो नमस्ते भुवनैकसिंह।